व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं महेशि सततं वागूर्मिकल्लोलिता। उत्फुल्लं धवलारविन्दम् अधरीकृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा। कर्पूरद्युतितस्करेण महसा कल्माषयत्यानन्दं श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते। आलिङ्गत्यतिपीवरां स्तनतटीं बिम्बाधरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतराम्। वैशद्येन च विश्वतापहरणक्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने। कामाक्षी स्मितकन्दलैस्तव तुलाम् आरोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्ना दशाम्। लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विपग्रामण्यः श्रुतिचामरैस्तरुणिमस्वाराज्यतेजोऽङ्कुरैः। आनन्दामृतुसिन्धुवीचिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मथानमन्दहसितैः मत्कं मनः कल्मषम्। उत्तुङ्गस्तनमण्डलीपरिचलन् माणिक्यहारच्छटा चञ्चच्छोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती। या वैदग्ध्यमुपैति शङ्करजटा कान्तारवाटी पतत्स्वर्वापि पयसः स्मितद्युतिरसौ कामाक्षि ते मञ्जुळा। सन्नामैकजुषा जनेन सुलभम्।